श्रुधे हवमिन्द्रमार्षण्यस्यामते धावने वसूनाम् इमा हि त्वामूर्जो वर्धयन्ति वसो गविस्सिन्धवो नक्षरन्तः सृजो महीरिन्द्रका अपि वः परिष्ठिता अहिनाशूरपूर्वीः अमर्त्यञ्चिद्दासं मन्यमानववाभिनदुग्धैर्वा वृधानः उक्थे शून्यशूरकेश चाकं स्तोमे शुन्द्ररुद्रिकेषु च तुभ्ये देतागासु मन्दसानः प्रवायुते सिस्रतेन शुभ्राः शुभ्रन्नुते शुष्मं वर्धयन्तः शुभ्रं वज्रं बाह्वोत्धानाः शुभ्रस्तमिन्द्रवावधानो अस्मेदासेर्वशः सूर्येण सह्याः गुहाहितं गुह्यं गोलमप्सुपेवतं वागिनं क्षियन्तम् उतो अपोद्यां तस्तभ्वां समहन्नहं शूरवीर्येण स्तवानुत इन्द्रपूर्व्या महानुतस्तमामनूतना कृतानि स्तवा वज्रं बाह्वोर्षन्तं स्तवा हरिः सूर्यस्य केतु हरेणुत इन्द्रवाजगन्तागतश्चितं स्वारमस्वाष्टां विसमना भूमिरप्रतिष्ठास्तं परपतिश्चत्सरिष्यन् निपरपतः सातिप्रगच्छन् सम्मातभिर्वावशानो अक्रान् दूरे पारे वाणीं वर्धगन्त इन्द्रेशतां धमनिं पप्रथन्नि इन्द्रो महासिन्धुमाशगानं मायाविनं वित्रमस्फुरन्निः अरे जेतां रोजसेभियाने कनिकृतो विष्णो अस्य वज्रात् अरोरवेत् विष्णो अस्य वज्रो मानुषिङ्गन्मानुषो निजूर्वात् निमागिनो दानवस्य माया